హరి ఓం శ్రీమన్నారాయణీయము ముప్పది ఒకటవ దశకము బలిదర్పశమనము భగవద్ అనుగ్రహవర్ణనము ప్రీత్యవత ప్రేక్షణ రచయన్ అంజలిదం భక్తం भवनमवनीं वापि सर्वं प्रदास्ये तामक्षीणां बलिगिरमुपाकर्ण्यकारुण्यपूर्णोऽपि अस्योत्सेकं दैत्यवंशं प्रशंसन् भूमिन् पादत्रयपरिमितां प्रार्थयामासी थत्वम् सर्वं देहीति तु निगदिते कस्य हास्यं न वा स्यात् विश्वे सन् मां त्रिपदमिह किं याचसे बालिसस्त्वं सर्वां भूमिं वृणु किममुनेत्यालप त्वां स दृप्यन् यस्माद्दर्पा त्रिपदपरिपूर्त्य क्षमः क्षेपवादान् बन्धं चासावगमदर्कोऽपि गाढोपशान्त्यै पादत्रय्यायदि न मुदितो विष्टपैर्नापि तुष्येत् इत्युक्तेऽस्मिन् वरद भवते धातु कामेथतोऽयं दैत्याचार्यस्तव खलु परीक्षार्थिनः प्रेरणात्तं हरिरयमिति व्यक्तमेवा बभाषे याचत्येवं यदि स भगवान् पूर्णकामोऽस्मि सोऽहं दास्याम्येव स्थिरमिति वदन् काव्यशक्तोऽपि दैत्यः विन्ध्यावल्या निजदयितया दत्तपाध्यायतुभ्यं चित्रं चित्रं सकलमपि स प्रार्पयत् तोय पूर्वं दिति कुलपतौ त्वय्य शेषार्पणं तत् व्यातन्वाने मुमुचुः ऋषयः सामराः पुष्पवर्षं दिव्यं रूपं तव च तदिदं पश्यतां विश्वभाजाम् उच्चैरुच्चैरवृधदवधीकृत्य विश्वाण्डभाण्डम् त्पादाग्रं निजपदगतं पुण्डरीकोद्भवोऽसौ कुण्डीतो यैरसि चदपुनाद्यज्जलं विश्वलोकान् हर्षोत्कर्षात् सुबहुननृते खेचरैरुत्सवेऽस्मिन् भेरीं निघ्नन् भुवनमचरज्जाम्बवान् भक्तिशाली तावद् दैत्यास्त्वनुमतिमृते भर्तुरारब्धयुद्धा देवोपेतैर्भवदनुचरैस्सङ्गताभङ्गमापन् कालात्मायं वसति पुरतो यद्वसात् प्राग्जिता स्मः किं वो युद्धैरिति बलिगिरा तेथ पातालमापुः पाशैर्बद्धं पतगपतिना दैत्यमुच्चैरवादि तार्तीकं दिश मम पदं किं न विश्वेश्वरोऽसि पादं मूर्ध्नि प्रणय भगवन् नित्यकम्पं वदन्तं प्रह्लादस्तं स्वयमुपगतो मानयन्नस्तवि दर्पोच्चित्यै विहितमखिलं दैत्यसिद्धोऽसि पुण्यैः लोकस्तेस्तु त्रिदिवविजयी वासवत्वं च पश्चात् मत्सायुज्यं भज च पुनरित्यन्वगृह्णा बलिं तं विप्रै सन्तानितमखवरः पाहि वातालये स बलिदर्पशमनमु भगवदनुग्रहमु अनु मुप्पदिकटव समाप्तमु ನಾರಾಯಣ ನಾರಾಯಣ ಗೋವಿಂದ ಶ್ರೀಮನ್ನಾರಾಯಣ ನಾರಾಯಣ ಗೋವಿಂದ ನಾರಾಯಣ ನಾರಾಯಣ ಗೋವಿಂದ ಲಕ್ಷ್ಮೀನಾರಾಯಣ ನಾರಾಯಣ ನಾರಾಯಣ ಗೋವಿಂದ ದಶಕಮು ಮುಪ್ಪತ್ತೆಂಡ ದಶಕು ಮತ್ಸ್ಯಾವತಾರು ಮಹಾಸುರೇಣ षष्ठान्तरान्तोद्यदकाण्डकल्पे निद्रोन्मुखब्रह्ममुखाद्भृतेषु वेदेष्वधित्सः किल मत्स्य रूपम् सत्यव्रतस्य द्रमिळादिभर्तुः नदीजले तर्पयतस्तदानीं करां जलौ सञ्ज्वलिता कृतिः त्वमदृश्यथाः कश्चन बालमीनः क्षिप्तं जले त्वां चकितं विलोक्य निन्येऽम्बुपात्रेण मुनिः स्वगेहं स्वल्पैरहोभिः कलसीं च कूपं वापीं सरश्चानशिषे विभो त्वं योगप्रभावाद्भवदाज्ञयैव नीतस्ततस्त्वं मुनिना पयोधिं पृष्टो मुना सप्ताहमास्वेति वदन्न यासीः प्राप्ते त्वदुक्ते धारा परिप्लुते भूमितले मुनीन्द्रः सप्तर्षिभिः सार्धमपारवारिण्युद् घूर्णमानः शरणं ययौ त्वां धरां त्वदादेशकरीमवाप्तां नौरूपिणी मारुरुहुस्तदा ते तत्कम्पकं त्रेषु च तेषु भूयः त्वमम्बुधेराविरभूर्महीयान् शशाकृतिं योजनलक्षदीर्घां दधानमुच्चैस्तरतेजसं त्वां निरीक्ष्यतुष्टा मुनयस्त्वदुक्त्या त्वत्तुङ्गश्रृङ्गे तरणिं बबन्धुः आकृष्टनौको मुनिमण्डलाय प्रदर्शयन् विश्वजगद्विभागान् संस्तूयमानोन् रुवरेण तेन ज्ञानं परं चोपदिशन्न चारीः कल्पावधौ सप्तमुनीन् पुरोवत् प्रस्थाप्य सत्यव्रतभूमिपं तं वैवस्वताख्यं मनुमादधानः క్రోధాగ్రీవమతో ప్రభం జనాగార పే ప్రపాయా మత్స్యావతారమోను ముప్పది రెండవ దశకము సమాప్తము అష్టమస్కందరిచ్ఛేదము సమాప్తము నవమ స్కందరిచ్ఛేదము ముప్పది మూడవ దశకము అంబరీశోపాఖ్యానము वैवस्वताख्यमनुपुत्र न नामक ना ना नरेन्द्रसुतोऽम्बरीषः ना सप्तार्णवावृतमही रेमे त्वत्सङ्गिषु त्वयि च सदैव त्वत्प्रीतये सकलमेव वितन्वतोऽस्य भक्त्यैव देवनचिरादभृथाः प्रसादं येनास्य याचन चक्रं भवान् प्रविततारसहस्रधारं सद्वादशीव्रतमथो भवदर्चनार्थं वर्षं दधौ मधुवने यमुनोपकण्ठे पत्न्या समं सुमनसा महतीं वितन्वन् पूजां द्विजेषु विसृजन् पशुषष्टिकोटिं तत्राथपारणदिने भवदर्चनां ते दुर्वाससास्य मुनिना भवनं प्रपेदे भोक्तुं वृतश्च संपेण परातिशीलो मन्दं जगामय नियमान् विधास्यन् राज्ञाथपारणमुहूर्तसमाप्तिखेदाद् वारैव वा पारणमकारि भवत्परेण प्राप्तो मुनिस्तदध दिव्यदृशाभिजानन् क्षिप्यन् क्रुधो धृतजटो वितता न कृत्यां कृत्यां च तामसि धरां भुवनं दहन्तीम् अग्रेऽभिवीक्ष्य नृपतिर्नपदाच्च कम्पे त्वद्भक्तबाधमभिवीक्ष्य ते कृत्यानलं सलभयन लभयन् मुनिमन्वधावीत् धावन्न शेषभुवनेषु भिया स पश्यन् विश्वत्रचक्रमपि ते गतवान् विरिञ्चन् कः कालचक्रमतिलङ्घयतीत्यपास्तः शर्वं व्ययौ स च भवन्तमवन्दतैव भूयो भवन् निलयमेत्य मुनिं न प्रोचे रोचे भवानहमृषे ननु भक्तदासः ज्ञानं तपश्च विनयान्वितमेव मान्यं याह्यम्बरीशपदमेव भजेति भूमन् तावत् समेत्य मुनिना स गृहीतपादो राजापसृत्य भवदस्त्रमसावनौषीत् चक्रे गते मुनिरदादखिलाशिषोऽस्मै वद्भक्तिमागसि कृतेऽपि कृपां च शंसन् राजा प्रतीक्ष्य मुनिमेकसमामना स्वान् साधुतमृषिं विसृजन् प्रसन्नम् భుక్ స్వయం వ్రతూత్పచ అంబరీశోపాఖ్యానోను ముప్పది మూడవ దశకము సమాప్తము నారాయణ నారాయణ గోవింద శ్రీమన్నారాయణ నారాయణ గోవింద నారాయణ గోవింద లక్ష్మీ నారాయణ గోవింద ముప్పో దశకము శ్రీరామచరితము गीर्वाणैरर्ध्यमानो दशमुखनिधनं कोसले स्पृश्य शृङ्गे पुत्रीयामिष्टिमिष्ट्वा ददुषि दशरथक्ष्माभृते पायसाग्र्यं तद्भुक्त्या तत्पुरं ध्रीष्वपि तिसृषु समं जातगर्भासु जातो रामस्त्वं लक्ष्मणेन स्वयमथ शत्रुघ्ननाम्ना कोदण्डी कौशिकस्य क्रतुवरमवितुं लक्ष्मणेनानुयातो यातो भूस्तातवाचा तवाच मुनिकथितमनुद्वन्द्वशान्ताद्वखेदः नॄणां त्राणाय बाणैर्मुनिवचनबलात् ताटकां पाटयित्वा लब्ध्वास्मादस्त्रजालं मुनिवनमगमो देव सिद्धाश्रमाख्यं मारीचन्द्रावयित्वा मखशिरसिशरैरन्य रक्षांसि निघ्नन् कल्यां कुर्वन्न हल्यां पथिपदरजसा प्राप्य वैदेहगेहं बिन्दानश्चान्द्रचूडं धनुरवनिसुतामिन्दिरामेव लब्ध्वा राज्यं प्रातिष्ठथास्त्वम् त्रिभिरपि च समं भ्रातृवीरैः सदारैः आरुन्धाने रुशान्धे भृगुकुलतिलके सङ्क्रमय्य स्वतेजो याते यातोऽस्ययोध्यां सुखमिह निवसन् कान्तया कान्तमूर्ते शत्रुघ्नेनैकदाथो गतवति भरते मातुलस्याधिवासं तातारब्धोऽभिषेकस्तव किल विहत केकयाधीश के पुत्र्या तातोक्त्या यातु पौरानारुध्यमार्गे गुहनिलयगतस्त्वं नावासन्तीर्यगङ्गामधिपदविपुनस्तं भरद्वाजमारात् नत्वा तद्वाक्यहेतोरतिसुखमवसच्चित्रकूटे गिरीन्द्रे श्रुत्वा पुत्रार्तिखिन्नं खलु भरतमुखात् स्वर्गयातं स्वतातं तप्तो दत्वाम्बु तस्मै निदधिता भरते पादुकान् मेदिनीं च अत्रिं नत्वाथ गत्वा वनमतिविपुलं दण्डकं चण्डकायं हत्वा दैत्यं विराधं सुगतिमकलयश्चारुभोः शारभङ्गीं नत्वागस्त्यं समस्ता शरनिकरसपत्राकृतिं तापसेभ्यः प्रत्यश्रौषीः प्रियैषी तदनु च मुनिना वैष्णवे दिव्यचापे ्रह्मास्त्रे चापि दत्ते पथिपितृसुहृदं वीक्ष्य भूयो जटायुं मोदाद्गोदा तटान्ते परिरमसि पुरा पञ्चवट्यां वधूट्य प्राप्तायाः सोऽपणख्या मदनचलधृते रथनैर्निस्सहात्मा तां सौमित्रौ विसृज्य प्रबलतमरुषा तेन निर्लो न नासां खरमभिपतितं दूषणं च त्रिमूर्धं व्यामिंसीराशरानप्ययुत समधिकांस्तत्क्षणा दक्षतो सोदर्या प्रोक्तवार्ता विवसदशमुखादिष्ट मारीच माया सारङ्गं सारसाक्ष्या स्पृहितमनुगतः प्रावधीर्बाणघातं तन्माया क्रन्दनिर्यापित भवदनुजां रावणस्तामहार्षीत् तेनार्तोऽपि त्वमन्तः किमपि मुदमधास्तद्वधोपायलाभात् भूयस्तन्विन् विचिन्वन्न दशमुखस्त्वद्वधूं मद्वधेनेत्युक्त्वा या ते जटायौ दिवमथ सुहृदः प्रातनोः प्रेतकार्यं गृह्णानं तं कबन्धं जघनिथ शबरीं प्रेक्ष्य पम्पातटे त्वं सम्प्राप्तो वातसूनुं भृसमुदितमनाः पाहि वातालये सा ముప్పది ముప్ప దశకము సమాప్తము ముప్పది ఐదవ దశకము శ్రీరామచరితము సుగ్రీవ మైత్రీ తదను భూయో लुलुविधयुगपत्पत्रिणा सप्त सालान् हत्वा सुग्रीवघातोऽद्यतमतुलबलं वालिनं व्याजवृत्या वर्षावेला मनैषीर्विरहतरलितस्त्वं मतङ्गाश्रमां ते सुग्रीवेणानुजोक्त्या सभयमभियता व्यूहितां वाहिनीं तां वृक्षाणां वीक्ष्य दिक्षु द्रुतमथदयिता मार्गणायावनम्रां सन्देशं चाङ्गुलीयं पवनसुतकरे प्रादिशो मोदशाली मार्गे मार्गे म मार्गे कपिभिरपि तदा त्वत्प्रिया सप्रयासैः त्वद्वार्ता जव सम्पाति सम्पाति वाक्य जनकजां वीक्ष्य दत्वाङ्गुलीयं प्रक्षुद्योद्यानमक्षपणचनरणः सोढबन्धोदसास्यं दृष्ट्वा प्लुष्ट्वा च लङ्कां झटिति स हनुमान् मौलिरत्नं ददौ ते त्वं सुग्रीवाङ्गदादि प्रबलकपि च मूचक्रविक्रान्तभूमि जलधिनिसि चरेन्द्रानुजा चरेन्द्रानुजाश्रियमाणः तत्प्रोक्तां शत्रुवार्तां रहसि निशमयन् प्रार्थनापाध्यरोष प्रास्ताग्नेयास्त्र तेजस्रसदुदधिगिरा लब्धवान् मध्यमार्गं कीसैराशान्तरोपाहृतगिरिनिकरैः से सेतुमाधाप्य यातो यातोन्यामर्द्य दंष्ट्रानखशिखरिशिलाशालशस्त्रैः स्वसैन्यैः व्याकुर्वन् सानुजस्त्वं समरभुवि परं विक्रमं शक्रजेत्रा वेगान्नागास्त्रबद्धः पतगपति भूः सौमित्रिस्त्वत्र शक्तिप्रहृतिगलद सुर्वातजानीतशैलघ्राणात्प्राणानुपेतो व्यकृणुत कुसृतिश्लाघिनं मायाक्षोभेषु वैभीषणवचन हृतस्तम्भनः कुम्भकर्णं सम्प्राप्तं व्यक्षिणोऽस्त्वम् गृह्णन् जम्भारि जम्भारिसम्प्रेषित रथकवचौ रावणेनाभियुध्यन् ब्रह्मास्त्रेणास्य भिन्दन् गळततिमबलामग्निशुद्धां प्रगृह्णन् देवश्रेणीवरोज्जीवित समरमृतै रक्षतैरुक्षसङ्घैः लङ्का भर्त्रा च साकं निज निजनगरमगा सप्रियः पुष्पकेण प्रीतो दिव्याभिषेकैरयुतसमधिकान् वत्सरान् पर्यरंसि मैथिल्यां पापवाच शिव शिव किल तां गर्भिणी मभ्यहो मभ्यहासीः शत्रुघ्नेनार्दयित्वा लवणनिसिचरं प्रार्थयश्चाल्मीकिगेः कृतवसतिरुपासूतसीता सुतौ ते वाल्मीकिस्त्वत्सुतोद्गापित मधुरकृते राज्ञया यज्ञवाटे सीतान् त्वय्याप्तु कामे क्षितिमविसदसौ त्वं च कालार्धितो भूः हेतोः सौमित्री घाति स्वयमथ सरयूमग्ननिःशेषभृत्यैः साकं नाकं प्रयातो निजपदमगमो देववैकुण्ठमाद्यम् सोऽयं मर्त्यावतारस्तव खलु नियतं मध्यशिक्षार्थमेवं विश्लेषार्तिर्निरागस्त्यजनमपि भवेत् कामधर्माति नो नो चेत् स्वात्मानुभूतेः त्वनु तव मनसो विक्रिया चक्रपाणे सत्वं सत्त्वैकमूर्ते पवनपुरपते व्याधुनो व्याधितापान् श्रीराम जय राम जय जय राम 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 जानकीकान्तस्मरणं जय जय राम राम जानक्याः कमलामलाञ्जलिपुटेयाः पद्मरागायिताः न्यस्ता राघवमस्तके च विलसत्कुन्दप्रसूनायिताः स्रस्तास्यामलकाय कान्तिकलिता या, या इन्द्रनीलायिता मुक्तास्ता शुभदा भवन्तु भवतां श्रीरामवैवाहिका रामचन्द्राय जनकराजज मनोहराय मामकाभीष्टदाय महितमङ्गलम् ಶ್ರೀರಾಮಚರಿತಮು ಅನು ಮುಪ್ಪ ದಶಕ ಸಮಾಪ್ತಮು ನಾರಾಯಣ ನಾರಾಯಣ ಗೋವಿಂದ ಶ್ರೀಮನ್ನಾರಾಯಣ ನಾರಾಯಣ ಗೋವಿಂದ ನಾರಾಯಣ ನಾರಾಯಣ ಗೋವಿಂದ ಲಕ್ಷ್ಮೀ ನಾರಾಯಣ ನಾರಾಯಣ ಗೋವಿಂದ ಹರಿ ಓಂ